ओं श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ओं ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यै ओं नमः शिवाय। ओं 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 श्रीगुरुभ्यो नमः। मोगिलिचर्लवेणुगोपालदत्तात्रेय स्वामिने नमः। ओं नमो नारायणाय। ओं नमो नारायणाय। ओं नमो नारायणाय। नारायण अष्टाक्षर महात्म्य स्तोत्रम्। ओं नमो नारायणाय। अध अष्टाक्षर महात्म्यम्। श्रीशुक उवाच किं जपमुच्यते तात सततं विष्णु तत्परः संसार दुःख सर्वेषां हिताय वद मे पितः। व्यास उवाच अष्टाक्षरं प्रवक्ष्यामि मंत्राणां मंत्रमुत्तमं यं जपन्मुच्यते मर्त्यो जन्म संसार बन्धनात्। हृत्पुण्डरीकमध्यस्थं शङ्खचक्रगदाधरम् एकाग्रमनसा ध्यात्वा विष्णुं कुर्याज्जपं द्विजः। एकान्ते निर्जनस्थाने विष्णवग्रे वा जलान्तिके जपेदष्टाक्षरं मन्त्रं चित्ते विष्णुं निधाय वै। अष्टाक्षरस्य मन्त्रस्य ऋषिर्नारायण स्वयं। छन्दश्च दैवी गायत्री परमात्मा च देवता। शुक्लवर्ण च ओङ्कारं नकारं रक्तमुच्यते। ओङ्कारं वर्णतः कृष्णं नाकारं रक्तमुच्यते। राकारं कुङ्कुमाभं कुङ्कुमाभं तु यकारं पीतमुच्यते। नाकारमञ्जनाभं तु यकारं बहुवर्णकम्। ॐ नमो नारायणायेति मन्त्रः सर्वार्थसाधकः। भक्तानां जपतां तात सर्वस्वर्गमोक्षफलप्रदः। वेदानां प्रणवेनैष सिद्धो मन्त्रः सनातनः। सर्वपापहर श्रीमान् सर्वमन्त्रेषु सोत्तवः। येनमष्टाक्षरं मन्त्रं जपन्नारायणं स्मरेत् सन्ध्यावसाने सततं सर्वपापैः प्रमुच्यते। एष एव परो मन्त्र एष एव परं तपः एष एव परो मोक्ष एष स्वर्गबुधाहृतः। सर्ववेदरहस्येभ्यः सार एष समुद्रोतः। विष्णुना वैष्णवानां हि हिताय मनुजां पुरा। एवं ज्ञात्वा ततो विप्रो अष्टाक्षरमिमं स्मरेत्। स्नात्वा शुचिः शुचौ देशे जपेत् पापविशुद्धये। जपेदाने च होमे च गमने ध्यानपर्वसु जपेन्नारायणं मन्त्रं कर्मपूर्वे परे तथा। जपेत् सहस्रं नियुतं शुचिर्भूत्वा समाहितः। मासि मासि तु तद्वादश्यां विष्णुभक्तो द्विजोत्तमः। स्नात्वा शुचिर्जपेद्यस्तो नमो नारायणं शतं स गच्छेत् परमं देवं नारायणमनामयं। गन्धपुष्पादिभिर्विष्णु अनेमनेरां विष्णुमनेनाराध्ययो जपेत्। महापातकयुक्तोऽपि मुच्यते नात्र संशयः। हृदि कृत्वा हरिं देवं मन्त्रमेनं तु यो जपेत् सर्वपापविशुद्धात्मा स गच्छेत् परमां गतिं। प्रथमेन तु लक्ष्येण आत्मशुद्धिर्भविष्यति। द्वितीयेन तु लक्ष्येण मनुसिद्धिमवाप्नुयात्। तृतीयेन तु लक्ष्येण स्वर्गलोकमवाप्नुयात्। चतुर्थेन तु लक्ष्येण हरे स्वामी सामीप्यमाप्नुयात्। पञ्चमेन तु लक्ष्येण निर्मलं ज्ञानमाप्नुयात्। तथा षष्ठेन लक्ष्येण भवेद् विष्णोः स्थिरामतिः। सप्तमेन तु लक्ष्येण स्वरूपं प्रतिपद्यते। अष्टमेन तु लक्ष्येण निर्वाणमधिगच्छति। स्वस्वधर्मसमायुक्तो जपं कुर्यात् द्विजोत्तमः। एतत्सिद्धिकरं मन्त्रमष्टाक्षरमन्तमतम् अष्टाक्षरमतन्द्रितः। दुःस्वप्नासुरपैशाच उरगा ब्रह्मराक्षसाः जापिनं नोपसर्पन्ति। चौरक्षुद्राधयस्तथा
एकाग्रमनसा व्यग्रो विष्णुभक्तो दृढो व्रतः जपेन्नारायणं मन्त्रं एतन्मृत्यो भयापहं मन्त्राणां परमो मन्त्रो देवतानां च दैवतं गुह्यानां परमं गुह्यम् ओङ्काराद्यक्षराक्षसाद्यर्थोङ्काराद्यक्षराष्टकम् आयुष्यं धनपुत्रांश्च पशून् विद्यान् महद्यशः धर्मार्थकाममोक्षांश्च लभते च जपन्नरः एतत् सत्यं च धर्म्यं च वेदश्रुतिनिदर्शनात् एतत् सिद्धिकरं नृणां मन्त्ररूपं न संशयः ऋषयः पितरो देवाः सिद्धास्वसुरराक्षसाः एतदेव परं जप्त्वा परां सिद्धिमितो गताः ज्ञात्वा यस्त्वात्मनः कालं शास्त्रान्तरविधानतः अन्तकाले जपन्नेति तद्विष्णो परमं पदं नारायणाय नम इत्ययमेव सत्यं संसारघोरविषसंहरणाय मन्त्रः शृण्वन्तु भव्यमतयो मुदितास्वरागा उच्चैस्वरामुपदिशां जघमूर्ध्वबाहुः भूत्वोर्ध्वबाहुरदाम् अद्याहं भूत्वोर्ध्वबाहुरद्याहं तच्च पूर्वं ब्रवीम्यहं हे पुत्रशिष्या शृणुत न मन्त्रोत्थास् शृणुत न मन्त्रोष्टाक्षरात् परः सत्यं सत्यं पुनः सत्यम् उत्क्षिप्य भुजमुच्यते वेदाचास्त्रं परं नास्ति न देवः केशवत्परः आलोच्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणः सदा इत्येतत् सकलं प्रोक्तं शिष्याणां तव पुण्यदं कदाश्च विविधाः प्रोक्ता मया भज जनार्दनम् अष्टाक्षरमिमं मन्त्रं सर्वदुःखविनाशनं जपपुत्रमहाबुद्धे यदि सिद्धिमभीप्ससि इदं स्तवं व्यासमुखात्तु निःसृतं सन्ध्यात्रये ये पुरुषाः पठन्ति ते धौतपाण्डुरपटा इव राजहंसाः संसारसागरमपेतभयास्तरन्ति इति श्रीनारायण अष्टाक्षरमाहात्म्यं स्तोत्रं सम्पूर्णम् ॐ नमो नारायणाय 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 श्रीवेङ्कटेशकवचमस्य अस्य श्रीवेङ्कटेशकवचस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषि गायत्री छन्दः श्रीवेङ्कटेश्वरो देवता ॐ बीजं ह्रीं शक्तिः क्लीं कीलकम् इष्टार्थे विनियोगः ध्यायेद्वेङ्कटनायकं करयुगे शङ्खं च चक्रं मुदा चान्ये पाणियुगे वरं घटितटे बिभ्राणमर्कच्छविं देवं देवसिकामणिं श्रियमधो वक्षोददानं हरिं भूषाजालमनेकरत्नखचितं दिव्यं किरीटाङ्गदं वराहः पातु मे शीर्षं येषां श्रीवेङ्कटेश्वरः शिखामिलापतिः कर्णो ललाटं दिव्यविग्रहः नेत्रे युगान्तस्थायी मे कपोले कनकाम्बरः नासिकामिन्दिरानाथो वक्त्रं ब्रह्मादिवन्दितः सुमुखं कामदः कण्ठमगस्त्याभीष्टदायकः हंसौ कंसान्तकः पातु कमटस्तनमण्डले हृत्पद्मं प्रापात्वदीनात्मा कुक्षिं कालाम्बरद्युतिः कटिङ्कोलवपुः पातु गुह्यं कमलस्कोशभृत्
नाभिं पद्मावती पद्मापतिः पातो करौ कल्मषनाशनः अङ्गुले हैमशैलेन्द्रो नखरानम्बरद्युतिः ऊरू तुम्बुरुगानज्ञो जानुनी शङ्खचक्रभृत् पादौ पद्मे क्षणः पातो गुल्बौ आकाशगाङ्गदः दिशो दिक्पालवन्द्याङ्घ्रिर्भार्यां पाण्डवतीर्दगः अव्यात् पुत्रान् श्रीनिवास सर्वकार्याणि गोत्रराट् वेङ्कटेश सदा पातु मद्भाग्यं देवपूजितः कुमारधारिका वासो भक्ताभीष्टाभयप्रदः लङ्काभयप्रदातु न प्रसातातु अम्बुसेवितपादुकः वाञ्छितं वरदो तद्दद्याद्वेङ्कटाद्रिशिखामणिः श्वेतवाराहरूपोऽयं येन रात्रिस्वरूपवान् रक्षेन्मान् कमलनाथः सर्वदा पातु वामनः श्रीनिवासस्य कवचं त्रिसञ्जं भक्तिमान् पठेत् तस्मिन् श्रीवेङ्कटाधीशः प्रसन्नो भवति ध्रुवम् आपत्काले जपेद्यस्तु शान्तिमायात्युपद्रवात् रोगप्रशमनं यान्ति त्रिजपेद्भानुवासरे सर्वसिद्धिमवाप्नोति विष्णुसायुज्यमाप्नुयात् इति श्रीवेङ्कटेशकवचं स्तोत्रं सम्पूर्णम् लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु ओम शांति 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 स्वस्ति।